पुरुषशतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति शतमनन्दं भवते शतमैश्वर्यं भवते शतमिति शतं दीर्घमायुः ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्री गुरवे नमः गुरवे सर्वलोकानां श्रीभवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः शुक्लाम्बरधरं विष्णुं जयवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानां एकदन्तोपास्महे विश्वकर्मादिशाम्बरेश्वरः पशोस्मै नमः प्रजापते रुद्राभरणाकुन्दशाम्बदेः सनः पशवान् पादस्वास्मान् पादस्मै नमः श्रीगुरुभ्यो नमः हरिः ओम् देवीं वाचमजलिं तदेवास्तां विश्वरूपाः पशवो वन्दे सामामनिरेशमोज्जन्मः